ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहृदिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते आत्मनेपदप्रकरणं पठन्तः स्मः। आत्मनेपदप्रकरणस्य अस्माकं क्रमे सप्तमः पाठः गतपाठः प्रवृत्तः। अस्मिन् सप्तमे पाठे वयं सर्वादौ तावत् आङो यमहनः इत्यत्र भारवेः आजघ्ने विषमविलोचनस्य वक्षः इत्यत्र अपि च भट्टेः आहध्वं मा रघूत्तमम् इति भट्टिप्रयोगे च इत्यत्र आहध्वम् आजघ्ने इत्यादि आत्मनेपदं यत् प्रयुक्तं तस्य सङ्गतिः कथम् इत्येतस्मिन् विषये ग्रन्थकारेण ये विचाराः उपस्थाप्यमानाः सन्ति तान् विचारानादाय अस्माभिः विमर्शः कृतः। तत्रोक्तं यत् ल्यब्लोपे पञ्चमी इति तु ल्यबन्तं विनैव तदर्थावगतिः यत्र तद्विषयम्। अतः ल्यब्लोपे पञ्चमी विभक्तिः तु वक्षः इत्यत्र रघूत्तमम् इत्यत्र वा न शङ्कनीया। ततः भेत्तुम् इत्यादि तुङन्ताध्याहारो वा अस्तु, नाम ल्यबन्तस्य नास्ति चेत् तर्हि तुङन्तस्य वा अत्र वयम् अध्याहारं कर्तुं शक्नुमः। समीपम् एत्य इति वा तत्र अध्याहारेण सङ्गतिः कर्तुं शक्यते इति तद्विषये अस्माभिः व्याख्यायां विस्तरेण पठितम्। ततः परम् आत्मनेपदेष्वन्यतरस्याम् इति सूत्रम् अस्माभिः पठितम्। अस्य सूत्रस्य अर्थः दृष्टः। हनोवदः देशः वा लुङि आत्मनेपदेषु परेषु आवधिषाताम् इति रूपाणि साधितानि। ततः हनः सिच् इति सूत्रं पठितं। सूत्रस्य अर्थः कित् स्यात् इति। हनः परतः सिच् यः तस्य कित्वातिदेशः एतेन सूत्रेण क्रियते। अनुनासिकलोपः फलं भवति कित्वविधानस्य। आहत आहसाताम् आहसत इत्यादीनि रूपाणि तत्र भवन्ति। ततः परं यमो गन्धने इति सूत्रम् अस्माभिः पठितं। सिच् कित् स्यात् इति सूत्रस्य अर्थः दृष्टः। नाम यमः गन्धनार्थे यः परतः सिच् तस्य कित्वं भवति। गन्धनं सूचनं परदोषाविष्करणमिति पठितम्। उदायता इत्यादीनि रूपाणि साधितानि। ततः अग्रे गन्धने किम् उदायंस्तपादम् इति प्रत्युदाहरणं दृष्टम्। आकृष्टवान् इत्यर्थः, नाम अत्र गन्धनार्थः न भवति। अतः प्रकृते गन्धनार्थाभावात् यमो गन्धने इत्यनेन सिचः कित्वमपि न भवति इति कृत्वा अनुनासिकलोपोऽपि न भवति इति। तदनन्तरं समोगं युर्च्छिभ्याम् इति सूत्रं पठितं पठ्यमानं च अस्ति। तत्र उक्तम् अकर्मकाभ्यामेव गं रुचिभ्यां, तत्रापि सम्पूर्वकाभ्यां परतः आत्मनेपदसंज्ञकः प्रत्ययः एव भवति इति तत्रोक्तं। सङ्गच्छते। ततः वागमः गमः परौ झलादि लिङ्सिचौ वा कितौ स्तः इत्युक्तम्। सङ्गसेष्ट सङ्गंसेष्ट समगत समगंस्त इत्यादि रूपाणि दृष्टानि तत्र लुङि लिङि लुङि च। ततः ऋच्छधातोः संमृच्छते संमृच्छिष्यते इत्यादीनि रूपाणि साधितानि। ततश्च दलकृत्यम् अत्र विचारितम्। अकर्मकाभ्यां किं ग्रामं सङ्गच्छति इति।
समीचीनं। तत्र अस्य नाम प्रकृते सकर्मकत्वं भवति इति कृत्वा नाम आत्मनेपदप्रत्ययविधानमत्र न भवति। अर्थभेदेन सकर्मकाकर्मकत्वं भवति। तत्सर्वं विस्तरेण अग्रे पठनीयमस्ति एकया कारिकया इति उक्तमेव। इति एतावत् पर्यन्तं पठितं। तत्र सङ्गच्छति इति परस्मैपदपक्षेपि रूपाणि वक्तव्यानि सन्ति। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। वागमः इको झल् इत्यतः झलिति लिङ्सिचावात्मनेपदेषु इत्यतः लिङ्सिचाविति असंयोगा लिट् इत्यतः किदिति च अनुवर्तते। तदाह गमः परौ इत्यादि समगतेति लुङिरूपं सिचः कित्वपक्षे अनुदात्तोपदेशिति मकारलोपे ह्रस्वादङ्गादिसिचो लुकु ततः संवृच्छते ऋच्छगतीन्द्रियप्रलयमूर्तिभावेषु इति तौदादिकस्य रूपम्। अत्र तौदादिकस्य ऋच्छतेरेव ग्रहणं न तु ऋच्छादेशस्येति सूचयितुं लृडन्तमप्युदाहरति संवृच्छिष्यते इति एतावत्पर्यन्तः व्याख्याभागः च अस्माभिः गते पाठे पठितः। अयं तत्र अस्मत्क्रमे सप्तमः पाठः आत्मनेपदप्रकरणस्य प्रवृत्तः। अधुना तावत् अस्मत्क्रमे अष्टमः पाठः आत्मनेपदप्रकरणस्य अग्रे आरब्धो भवति। अस्मिन् पाठे आदौ तावत् सम उपसर्गपूर्वात् गन्धधातोः सकर्मकत्वपक्षे परस्मैपदत्वं भवति इति रूपाणि वदामः। तत्र सङ्गच्छति सङ्गच्छन्तः सङ्गच्छन्ति सङ्गच्छति सङ्गच्छन्तः सङ्गच्छतः सङ्गच्छामि सङ्गच्छावः सङ्गच्छामः इति सञ्जगाम सञ्जग्मतुः सञ्जग्मुः सञ्जगमिथ सञ्जग्मथुः सञ्जग्म सञ्जगाम सञ्जगम सञ्जग्मिव सञ्जगमिव लुटि सङ्गन्ता सङ्गन्तारौ सङ्गन्तारः सङ्गन्तासि सङ्गन्तास्थः सङ्गन्तास्थः सङ्गन्तास्मि सङ्गन्तास्वः सङ्गन्तास्मः लृटि सङ्गमिष्यति सङ्गमिष्यतः सङ्गमिष्यन्ति सङ्गमिष्यसि सङ्गमिष्यत्थः सङ्गमिष्यतः सङ्गमिष्यामि सङ्गमिष्यावः सङ्गमिष्यामः लोटि सङ्गच्छतु सङ्गच्छतात् सङ्गच्छतां सङ्गच्छन्तु सङ्गच्छ सङ्गच्छतात् सङ्गच्छतं सङ्गच्छत सङ्गच्छानि सङ्गच्छावः सङ्गच्छामः। ततः लङि समगच्छत् समगच्छतां समगच्छन् समगच्छः समगच्छतं समगच्छत समगच्छं समगच्छावः समगच्छामः। विधिलिङि सङ्गच्छेत् सङ्गच्छेतां सङ्गच्छेयुः सङ्गच्छेः सङ्गच्छेतं सङ्गच्छेत सङ्गच्छेयं सङ्गच्छेव सङ्गच्छेम। ततः आशीर्लिङि सङ्गम्यात् सङ्गम्यास्तां सङ्गम्यासुः सङ्गम्याः सङ्गम्यास्तं सङ्गम्यास्तः सङ्गम्यासं सङ्गम्यास्व सङ्गम्यास्म लुङि समगमत् समगमतां समगमन् समगमः समगमतं समगमत समगमं समगमाव समगमाम लृङि समगमिष्यत् समगमिष्यतां समगमिष्यन् समगमिष्यः समगमिष्यतं समगमिष्यत समगमिष्यं समगमिष्याव समगमिष्याम। समीचीनं। ततः अग्रे अत्र वार्तिकं भवति। वार्तिकम् इदानीं पठामः। तत्र व्याख्याता कथयति विधिप्रच्छिस्वरदीनामिति मूले पश्यामश्चेत् विधिप्रच्छिस्वरदीनामुपसङ्ख्यानम् इति विधिः प्रच्छिः स्वरतिः एते त्रयः धातवः। एतेषां त्रयाणां धातूनामपि अत्र उपसङ्ख्यानं सूत्रे कर्तव्यम्। अत एव केचन अत्र वार्तिकं पृथक् परिगणयन्ति, केचन एकमेव सूत्रमपि अत्र परिगणयन्ति खलु। क्वचित् अष्टाध्याय्याः सूत्रपाठेषु समोगं युर्छि विधिप्रच्छि स्वरतिभ्यः इति एवमपि दृश्यते क्वचित् सूत्रं। तत्र अदादिगणे विदधातुः प्रच्छधातुः स्वरधातुः एवं रीत्या धातवः पठिताः खलु।
तेभ्यः सम उपसर्गपूर्वकात् एतेभ्यः धातुभ्यः अपि परस्मैपदप्रत्यये एव वक्तव्याः इति तत्र वदन्ति केचन। समीचीनं। क्षन्तव्यः आत्मनेपदप्रत्ययः भवति इति एतेन वार्तिकेन उच्यते। केचन तु सूत्रभेदं कथयन्ति। अस्तु, व्याख्याता कथयति सम इत्यनुवर्तते, नाम सम इत्येतस्य अनुवर्तनम् अत्र भवति इति। ततः अग्रे कथयति, वार्तिकस्य अर्थं कथयति वा इति। सम्पूर्वेभ्यः विधिप्रच्छिस्वर्तिभ्यः आत्मनेपदमित्यर्थः इति। समीचीनं। ततः वेत्तेरिति, आदौ तु नैव, अग्रे भिन्नः विषयः वर्तते। आदौ अत्र पूर्वम् उदाहरणानि उच्यमानानि सन्ति। संवित्ते संविदाते इति, नाम प्रथमपुरुषस्य एकवचने संवित्ते इत्येव, द्विवचने संविदाते इति भवति आतामीपरतः। बहुवचने विशेषः उच्यमानः अस्ति। सम्यक्। तदर्थम् अग्रिमं सूत्रम् अस्माभिः पठनीयं वर्तते। तत्र वेत्तेर्विभाषा इत्यस्ति। साप्तमिकमिदं सूत्रं भवति, अर्थात् सप्तमाध्यायस्थं। तत्र वेत्तेः इति पञ्चम्यन्तं भवति। वेत्ति इत्येतस्य ष्टिपानिर्दिष्टस्य पञ्चम्यन्तं, पञ्चमीविभक्तेः एकवचनान्तं। विभाषा इति प्रथमान्तं, प्रथमाविभक्तेः एकवचनान्तं भवति। झोन्तः इत्यतः झ इत्यनुवर्तते। अदभ्यस्तात् इत्यतः तत्र अत् इति प्रथमं पदं भवति। तद् अत्र लभ्यते विभक्तिविपरिणामेन। शीमोरुट् इत्यतः रुट् इति च अनुवर्तते। व्याख्याता कथयति झोन्तः इत्यतः झ इत्यनुवृत्तः, अदभ्यस्तात् इत्यतः अदित्यनुवृत्तं षष्ठ्या विपरिणम्यते। नाम तत्र वस्तुतः प्रथमान्ततया वर्तते, अत्र षष्ठ्यन्ततया विपरिणामं स्वीकृत्य आयाति इति भावः। समीचीनं। ततः तत्र अग्रे शीमोरुटि इत्यतः रुडिति, ततः वेत्तेः परस्य इत्यादि सूत्रार्थः द्रष्टव्यः। वेत्तेः परस्य झस्य झस्य आतः रुडागमः वा स्यात्, विकल्पेन रुडागमः अत्र भवति। शेरते इत्यादीनि रूपाणि पूर्वं साधितानि खलु अस्माभिः। अतः प्रकृते नाम सैव रुट् अत्रापि वर्तते इति। झ प्रत्ययः सर्वदापि आत्मनेपदे परतः एव लप्स्यते, यतोहि झ इति आत्मनेपदसंज्ञां भजते। अतः एतेन सूत्रेण, एतेन वार्तिकेन, केन विधिप्रच्छिस्वर्तीनामुपसङ्ख्यानम्, एतेन प्रकृते विदधातोः परतः सम उपसर्गपूर्वकतः विदधातोः परतः झ प्रत्ययः विहितः एव अस्ति अस्माभिः। सम्यक्। अतः तत्र रुटः पक्षे संविद्रते इति रूपं बहुवचने भवति। रूढभावपक्षे संविदते इति च रूपं भवति। समीचीनम्। एतद् अग्रेपि सर्वत्र द्रष्टव्यम्, एवं खलु। इति मूले बहुवचनस्य रूपद्वयम् एतत् सूत्रस्य उदाहरणत्वेन प्रदत्तम्। अन्यानि अपि रूपाणि अत्र द्रष्टव्यानि। मध्यमपुरुषे संवित्से, संविदाथे, संविद्ध्वे, संविदे, संविद्महे, संविद्महे, एवं खलु। इति
प्रथम इति लटि रूपाणि भवन्ति। लिटि संविविदे संविविदाते संविविदिरे संविविदिषे संविविदाथे संविविदिध्वे संविविदे संविविदिवहे संविविदिमहे। लुटि संवेत्ता संवेत्तारौ संवेत्तारः संवेत्तासे संवेत्तासाथे संवेत्ताध्वे संवेताहे संवेत्तास्वहे संवेतास्महे। लृटि संवेत्स्यते संवेत्स्ये संवेत्स्यते संवेत्स्येते संवेत्स्यन्ते संवेत्स्यते संवेत्स्येते संवेत्स्यध्वे संवेत्स्ये संवेत्स्यावहे संवेत्स्यामहे। एवं खलु। ततः अग्रे लोटि संवित्तां संविदातां बहुवचने तदेव वेतेर्विभाषा। अत्रापि सः रुड् विकल्पः स्मर्तव्यः। संविद्रतां संविदताम् इति बहुवचने। संवित्स्व संविदातां संविद्धुम् इति मध्यमपुरुषे, उत्तमपुरुषे संविदै संविदावहै संविदामहै इति लोटिरूपाणि भवन्ति। लङि अपि भविष्यति सः झस्य रुडादेशः। वेतेः परस्य झस्य अतः आदेश झस्य अतः रुडागमः विकल्पेन भवति इति भावः। सूत्रार्थः बुद्धौ स्थापनीयः। समीचीनं। तर्हि समवित्त समविदातां बहुवचने समविद्रत इति रुटः पक्षे, रुडभावपक्षे समविदता इति। मध्यमपुरुषे संवित्थाः समवित्थाः समविदातां समविद्धुं समविदि समविद्वहि समविद्महि। विधिनी संविदीत संविदीयातां संविदीरन् संविदीथाः संविदीयातां संविदीध्वं संविदीय संविदीवहि संविदीमहि। आश्लिङ्गि संवित्सीष्ट संवित्सीयास्तां संवित्सीरन् संवित्सीष्ठाः संवित्सीयास्तां संवित्सीढ्वं संवित्सीय संवित्सीवहि संवित्सीमहि। लुङि समवित्त समवित्सातां समवित्सता समवित्थाः समवित्सातां समविद्ध्वं समवित्ते समवित्तावहि समवित्तामहि। एवं खलु। लृङि समवेत्स्यत समवेत्स्येतां समवेत्स्यन्त समवेत्स्यथाः समवेत्स्येतां समवेत्स्यध्वं समवेत्स्ये समवेत्स्यावहे समवेत्स्यामहे इति इमानि अत्र रूपाणि भवन्ति। सम्यक्। ततः अग्रे पृच्छ धातोः रूपं दत्तं वर्तते। सम्पृच्छते। यतोहि वार्तिके प्रच्छी धातुः नाम प्रच्छजींसायाम् इति धातुः निर्दिष्टः वर्तते खलु। अतः तदीयानि अपि रूपाणि अत्र वयं वदामः। लटि सम्पृच्छते सम्पृच्छेते सम्पृच्छन्ते सम्पृच्छसे सम्पृच्छेथे सम्पृच्छध्वे सम्पृच्छे सम्पृच्छावहे सम्पृच्छामहे। अत्र तु रुटः प्रसङ्गः नास्ति। अस्तु। लिटि सम्पपृच्छे सम्पपृच्छाते सम्पपृच्छिरे सम्पपृच्छिषे सम्पपृच्छाथे सम्पपृच्छिड्वे सम्पपृच्छे सम्पपृच्छिवहे सम्पपृच्छिमहे। सम्यक्। इति लुटि इमानि रूपाणि सम्पन्नानि। क्षन्तव्य लिटि। इदानीं लुटि वदामः। सम्प्रष्टा सम्प्रष्टारौ सम्प्रष्टारः सम्प्रष्टासे सम्प्रष्टासाथे सम्प्रष्टाध्वे सम्प्रष्टाहे सम्प्रष्टास्वहे सम्प्रष्टास्महे। लृङि सम्प्रक्षते सम्प्रक्षेते सम्प्रक्ष्यन्ते सम्प्रक्षसे सम्प्रक्षेथे सम्प्रक्षध्वे सम्प्रक्षे सम्प्रक्ष्यावहे सम्प्रक्ष्यामहे। ततः लोटि सम्पृच्छतां सम्पृच्छेतां सम्पृच्छन्तां सम्पृच्छस्व सम्पृच्छेतां सम्पृच्छध्वं सम्पृच्छै सम्पृच्छावहै सम्पृच्छामहै। लङि समपृच्छत समपृच्छेतां समपृच्छन्त समपृच्छथाः समपृच्छेतां समपृच्छध्वं समपृच्छे समपृच्छावहि समपृच्छामहि। विधिनी सम्पृच्छेत सम्पृच्छेयातां सम्पृच्छेरन् सम्पृच्छेथाः सम्पृच्छेयातां सम्पृच्छेध्वं सम्पृच्छेय समपृच्छेवहि सम्पृच्छेमहि। आश्लिङ्गि
सम्पृच्छिक्षीष्ट सम्पृच्छिक्षीयास्तां सम्पृच्छिक्षीरन् सम्पृच्छिक्षीष्ठाः सम्पृच्छिक्षीयास्तां सम्पृच्छिक्षीध्वं सम्पृच्छिक्षीय सम्पृच्छिक्षीवहि सम्पृच्छिक्षीमहि लुङि समपृक्षिष्ट समपृक्षिषातां समपृक्षिषता समपृक्षिष्ठाः समपृक्षिषातां समपृक्षिध्वं समपृक्षिषि समपृक्षिष्वहि समपृक्षिष्महि लङि क्षन्तवे लृङि समप्रक्षता समप्रक्षेतां समप्रक्षन्ता समप्रक्षथाः समप्रक्ष्येथां समप्रक्षध्वं समप्रक्षे समप्रक्ष्यावहि समप्रक्ष्यामहि इति इमानि रूपाणि अत्र भवन्ति। अग्रे तत्र सृशब्दोपतापयोः इत्यविधातुः तत्र अस्माभिः पठितः खलु। वार्तिकपि स्वरति इति स्थिपानिर्देशेन अयं धातुः निर्दिष्टः अस्ति खलु। अतः एतदीयानि अपि रूपाणि वदामः। तत्र मूले एकं रूपं दत्तमस्ति संस्वरते एवं खलु। ततः संस्वरते संस्वरेते संस्वरन्ते संस्वरसे संस्वरेथे संस्वरध्वे संस्वरे संस्वरावहे संस्वरामहे समीचीनं। लिटि संस्वरे संस्वराते संस्वरिरे नैव संसस्वरे संसस्वराते संसस्वरिरे संसस्वरिषे संसस्वराथे संसस्वरिध्वे संसस्वरे संसस्वरिवहे संसस्वरिमहे लुटि संस्वर्ता संस्वर्तारौ संस्वर्तारः संस्वर्तासे संस्वर्तासाथे संस्वर्ताध्वे संस्वर्ताहे संस्वर्तास्वहे संस्वर्तास्महे लृटि संस्वरिष्यते संस्वरिष्येते संस्वरिष्यन्ते संस्वरिष्यसे संस्वरिष्येथे संस्वरिष्यध्वे संस्वरिष्ये संस्वरिष्यावहे संस्वरिष्यामहे। ततः लोटि संस्वरतां संस्वरेतां संस्वरन्तां संस्वरस्व संस्वरेथां संस्वरध्वं संस्वरै संस्वरावहै संस्वरामहै लङि समस्वरता समस्वरेतां समस्वरन्त समस्वरथाः समस्वरेथां समस्वरध्वं समस्वरे समस्वरावहि समस्वरामहि विधिनि संस्वरेता संस्वरेयातां संस्वरेरन् संस्वरेथाः संस्वरेयाथां संस्वरेध्वं संस्वरेया संस्वरेवहि संस्वरेमहि आशिलिङि संस्वरिषीष्ट संस्वरिषीयास्तां संस्वरिषीरन् संस्वरिषीष्ठाः संस्वरिषीयास्थां संस्वरिषीध्वं संस्वरिषीय संस्वरिषीवहि संस्वरिषीमहि लुङि समस्वरिष्ट समस्वरिषातां समस्वरिषत समस्वरिष्ठाः समस्वरिषाथां समस्वरिध्वं समस्वरिषि समस्वरिष्वहि समस्वरिष्महि लृङि समस्वरिष्यता समस्वरिष्येतां समस्वरिष्यन्त समस्वरिष्यथाः समस्वरिष्येथां समस्वरिष्यध्वं समस्वरिष्ये समस्वरिष्यावहि समस्वरिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। अत्र इतोपि केषाञ्चन तत्र वार्तिक नाम धातूनाम् अन्तर्भावः क्रियमाणः वर्तते आत्मनेपदविधानार्थम्। अतः तदर्थमग्रे वार्तिकं पठ्यमानमस्ति। वार्तिकं पश्यामः। तत्र व्याख्याता इङ्गितं करोति अर्तिषुदृशिभ्य इति मूले अस्ति खलु वार्तिकम् अर्तिषुदृशिभ्यश्चेति वक्तव्यम्। तत्र अर्तिश्च शुश्च दृशिश्च अर्तिषु दृशयः तेभ्यः अर्तिषु दृशिभ्यः पञ्चमी बहुवचनान्तं च इति अव्ययम् इति च अव्ययं वक्तव्यमिति प्रथमान्तम्। सम्यक्। तत्र सम्पूर्वेभ्यस्तङिति शेषः नाम व्याख्यात्र वार्तिकार्थः उच्यमानः अस्ति। नाम सम उपसर्गात् परतः ऋ इति धातुः षृ इति धातुः दृश इति धातुः
ऋगतौ शुश्रवणे दृशप्रेक्षणे एवमस्ति खलु, दृशिरप्रेक्षणे एवमस्ति खलु। एतेभ्यः धातुभ्यः आत्मनेपदं भवति, आत्मनेपदप्रत्ययो भवति इति भावः। एवं खलु। तत्र कथयति मूले अर्तीति द्वयोर्ग्रहणं, व्याख्याता कथयति द्वयोरिति बहुवादिकस्य इयर्तेश्च इत्यर्थः। नाम बहुवादिकस्यापि जुहोत्यादिगणे पठितस्यापि अत्र ग्रहणं भवति इति भावः। बहुवादिकस्य इयर्तेश्च इति कथयति। एवं खलु। अतः द्वयोः अपि ग्रहणं। तत्र भवादिगणे ऋगतिप्रापणयोः इत्यस्ति, जुहोत्यादिगणे ऋगतौ, उभयोः अपि ग्रहणं भवति। समीचीनम्। अस्तु, अङ्विधौ साक्षात् अग्रे तत्र लुङः विषये उच्यमानं वर्तते। किम्? अङ्विधौ तु इयर्तेः एव इत्युक्तं। कथयति अङ्विधौ तु इति नाम सर्तिषास्त्यर्तिभ्यश्च, एवं खलु, इत्यत्र इत्यर्थः। एवं खलु। तत्र कोऽर्थः सर्तिषास्त्यर्तिभ्यश्च इति चेत् सृ शास् अपि च ऋ इत्येतेभ्यः परतः च्लेः अङादेशः भवति। अतः तत्र लुङ एव अत्र विषयः अयम् उच्यमानः वर्तते। तत्र अर्तिषु-दृशि इति अस्ति खलु। मा स्मृषाताम् इति यद् रूपं, मा स्मृशत इति इमानि यानि रूपाणि उच्यमानानि सन्ति, इमानि तु लुङि उच्यमानानि सन्ति। वयं तावत् लुङः पूर्वं लट आरभ्य आशीर्लिङ्गं यावन्ति रूपाणि अत्र सम्भवन्ति, तानि रूपाणि अत्र कथयामः, तेषाम् अत्र रूपाणि वदामः। तत्र लटि संमृच्छते, एवं खलु। सम उपसर्गः, ऋ धातुः, तस्य स्थाने पाघ्राद्मस्थाम्नान्दाणदृश्यर्थित्यनेन ऋच्छादेशः बहुवादिकस्य स्थाने। समीचीनं। यतः शितपरकत्वं लभ्यते बहुवादिकश्चेत्। अपरः यदि वर्तते तौदादिकः इत्युक्तं खलु, नैव जौहोत्यादिकः, ततः शितपरकत्वं न लभ्यते। अतः ऋच्छ इति जायते। ऋ इत्यस्य स्थाने ऋच्छादेशे संमृच्छ, अस्मात् आत्मनेपदे सति संमृच्छते, संमृच्छेते, संमृच्छन्ते, संमृच्छसे, संमृच्छेते, संमृच्छध्वे, संमृच्छे, संमृच्छावहे, संमृच्छामहे इति इमानि लटि रूपाणि भवन्ति। समीचीनम्। यत्र येषु लकारेषु शितपरकत्वं न भवति तत्र तु अयं ऋच्छादेशः न भविष्यति। अतः लिटि तत्र समोपसर्गपूर्वकत्वात् समारे, समाराते, समारिरे, एवं खलु। धातोः द्वित्वम्, अभ्यासकार्यम्, अभ्यासस्य उरदादेशः, पुनः तस्य दीर्घादिकं कृत्वा एवं रूपाणि लभ्यन्ते। समारे, समाराते, समारिरे, समारिषे, समाराते, समारिध्वे, समारे, समारिवहे, समारिमहे। ततः लुटि समर्ता, समर्तारौ, समर्तारः, समर्तासे, समर्तासाथे, समर्ताध्वे, समर्ताहे, समर्तास्वहे, समर्तास्महे। लृटि समरिष्यते, समरिष्येते, समरिष्यन्ते, समरिष्यसे, समरिष्येथे, समरिष्यध्वे, समरिष्ये, समरिष्यावहे, समरिष्यामहे। लुटि तत्र संमृच्छतां, समृच्छेतां, संमृच्छन्तां, संमृच्छस्व, संमृच्छेतां, संमृच्छध्वं, संमृच्छेयि, संमृच्छावहै, संमृच्छामहै।
लङि समार्थता समार्थ्येतां समार्थन्ता समार्थथाः समार्थ्येतां समार्थध्वं समार्थ्ये समार्थावहि समार्थामहि ततः विधिलिङि समृच्छेता समृच्छेयातां समृच्छेरन् समृच्छेथाः समृच्छेयातां समृच्छेध्वं समृच्छेय समृच्छेवहि समृच्छेमहि लुङि समृषीष्ठ समृषीयास्तां समृषीरन् समृषीष्ठाः समृषीयास्तां समृषीध्वं समृषीय समृषीवहि समृषीमहि इति आशीर्लिङ्गि लुङिन आशीर्लिङ्गि लुङि तत्र आडजादिनाम आटश्च अतः समार्तसमार्षातां समार्षता समार्थाः समार्षातां समार्थं समार्षि समार्ष्वहि समार्ष्महि लृङि स्मारिष्यता स्मारिष्येतां स्मारिष्यन्त स्मारिष्यथाः स्मारिष्येतां स्मारिष्यध्वं स्मारिष्ये स्मारिष्यावहि स्मारिष्यामहि मूले तु तत्र मा स्मृत इति दत्तं खलु तत्र कथयति व्याख्याता उश्च इति सिचः कित्वान्न गुणः ह्रस्वादङ्गात् इति लोपः माङ्योगे मा स्मृत इत्यादि उश्च इति सिचः कित्वान्न गुणः एवं खलु मा स्मृत एवं खलु आटि तु सति वृद्धिः भवति अतः पूर्वं यानि उक्तानि रूपाणि तानि अपि अवधेयानि कथयति माङ्योगे मा स्मृत इत्यादि तदेव माङ्योगाभावे तु स्मार्ते इत्यादि इत्येवं भौवादिकस्य हृधातोः रूपम् इत्यर्थः माङ्योगाभावाद् आडभावः अथ माङ्योगाभावे आडागमे उदाहरति स्मार्तेति मूले तानि उक्तानि एव खलु अस्माभिः रूपाणि पूर्वं स्मार्त स्मार्षातां स्मार्षत इति च भ्वादेः सम्यक् नाम माङः योगे आडभावात् स्मृत स्मृषातां स्मृशत स्मृथाः स्मृषातां स्मृध्वं स्मृषि स्मृष्वहि स्मृष्महि अथवा स्मृशे स्मृष्वहि स्मृष्महि इत्यादीनि रूपाणि अत्र ज्ञेयानि इति मम भाति एवं खलु तत्र व्याख्याता अग्रे स्मार्त इत्येतस्य प्रक्रियां दर्शयन् अस्ति कथयति सम् आ ऋ स त इति स्थिते उश्च इति कित्वात् गुणनिषेधे आटश्च इति वृद्धिं बाधित्वा परत्वात् ह्रस्वादङ्गात् इति सिचो लोपे आटश्च इति ऋकारस्य वृद्धौ रपरत्वे रूपं न च सिज्लोपस्य असिद्धत्वात् आटश्च इति वृद्धौ कृतायां ह्रस्वादङ्गात् इति सिज्लोपस्य अप्रवृत्त्या समार्ष्ट इत्येव उचितमिति वाच्यं कुतः सिज्लोपः एकादेशे सिद्धो वाच्यः इति पूर्वं पठितमस्ति इति वचनेन पूर्वं सिज्लोपे पश्चात् आटश्चेति वृद्धेः प्रवृत्तिसम्भवादित्यलम् एवं खलु इति पूर्णतया अत्र स्पष्टतामेव कृतवान् ग्रन्थकारः सम्यक् नाम व्याख्यात्रा मूले तु इङ्गितं कृतम् इति कथयति मूले उक्तं खलु समार्त समार्षातां समार्षत इति भ्वादेः नाम भ्वादौ पठितस्य इमानि रूपाणि एवं ज्ञातव्यानि अग्रे श्लूबीकरणस्य नाम जुहोत्यादिगणपठितस्य विषये विशेषाः अधुना अग्रे उच्यमानाः सन्ति तत्र वयं लट आरभ्य आदौ आशीर्लिङ्गं यावत् आगच्छामः ततः परं अत्रापि रूपाणि वदिष्यामः अत्रापि नाम अस्माकं मूले लुङि यः विशेषः उच्यमानः अस्ति एतं विशेषम् आदायापि वयम् अग्रे विमर्शं करिष्यामः तत्र प्रक्रियामपि यदि पश्यामः लटि प्रथमपुरुषस्य एकवचने समुपसर्गः भवति ऋ धातुः भवति त इति प्रत्ययः भवति शपः श्लुः भवति यतोहि जोहोत्यादि गणस्य विषये वयं जुहोत्यादिगणस्थस्य विषये अधुना वयं वदन्तः स्मः ततः धातोः द्वित्वं भवति ऋ सं ऋ त अर्तिविप्रत्ययोश्च इत्यनेन अभ्यासस्य इत्वं भवति सम् इ
ऋत ततः अभ्यासस्य सवर्ण इत्यनेन इय आदेशः भवति सम् इय ऋत ततः समीय ऋत गुणः भवति संयुरुत संयुरुत नैव वर्णसम्मेलनं भवति संयुरुत संयुरुते इति जायते ततः संयुरुते इति एकवचने द्विवचने तु धातोः यण् भवति क्षन्तव्यः समीयुरुते इति एकवचने द्विवचने समीयिराते बहुवचने समीयिरते समीयिरुसे समीयिराथे समीयिर्ध्वे समीयिरे समीयिरिवहे समीयिरिमहे एवं रूपाणि अत्र ज्ञातव्यानि लिटि ऋच्छितृताम् इत्यनेन गुणः भवति अन्यानि अभ्याससम्बद्धानि कार्याणि भवन्ति तत्र समारे समाराते समारिरे समारिषे समाराथे समारिध्वे समारे समारिवहे समारिमहे लुटि समर्ता समर्तारौ समर्तारः समर्तासि समर्तास्थः समर्तास्थ समर्तास्मि समर्तास्वः समर्तास्मः सम्यक् ततः लृटि समरिष्यते समरिष्येते समरिष्यन्ते समरिष्यसे समरिष्येथे समरिष्यध्वे समरिष्ये समरिष्यावहे समरिष्यामहे लोटि तत्र समीयुरुतां समीयुर्येतां खलु योजना समीयिरेतां समीयिरन्तां समीयिरस्व समीयिरेथां समीयिरध्वं समीयिरै समीयिरावहि समीयुरामहि लङि आडश्च आडजादीनां समय्युरुता समय्युरातां समय्युरता समय्युरुधाः समय्युराथां समय्युरुध्वं समय्युरि समय्युरिवहि समय्युरिमहि विद्रिङि समीय्युरीता समीय्युरीयातां समीय्युरीरन् समीय्युरीधाः समीय्युरीयाथां समीय्युरीध्वं समीय्युरीय समीय्युरीवहि समीय्युरिमहि आशीलिङि समृषीष्ट समृषीयास्तां समृषीरन् समृषीष्ठाः समृषीयास्थां समृषीध्वं समृषीय समृषीवहि समृषीमहि इति इमानि रूपाणि अत्र भवन्ति ततः लुङि व्याख्याता कथयति इयर्ते स्थिति मूले उक्तं इयर्तेस्तु मा समरत मा समरेतां मा स्मरन्त इति नाम आटः पक्षे क्षन्तव्यः माङः योगे आडभावे इमानि रूपाणि उच्यमानानि सन्ति व्याख्याता कथयति श्लुविकरणस्य ऋधातोः इत्यर्थः मा समरते इति कथयति सर्तिशास्त्रीर्तिभ्यश्च इत्यङ् तत्र इयर्तेर्ग्रहणादिति भावः रीदृशो गुणः इति गुणः खलु अतः मा समरत मा समरेतां मा समरन्त मा समरथाः मा समरेथां मा समरध्वं मा समरेवहि मा समरेमहि एवं लुङि आडभावपक्षे आटः पक्षे तु समारता समारेतां समारन्ता इति च इत्यपि रूपाणि उक्तानि दृश्यन्ते खलु तत्र व्याख्याता कथयति समारत इति आटश्चेति वृद्धिः इति चेति नाम इयर्तेः रूपमित्यन्वयः अतः समारता समारेतां समारन्ता समारथाः समारेथां समारध्वं समारे समारावहि समारामहि इति लुङि रूपाणि भवन्ति लृङि समारिष्यता समारिष्येतां समारिष्यन्त समारिष्यथाः समारिष्येथां समारिष्यध्वं समारिष्ये समारिष्यावहि समारिष्यामहि इमानि रूपाणि ज्ञातव्यानि सम्यक् अग्रे कथयति तदेवम् अर्तिश्रूदृशिभ्यः वार्तिकम् अर्तिश्रूदृशिभ्यश्चेति वक्तव्यम् इत्यत्र अर्तिप्रपञ्चम् उक्त्वा श्रुधातोरुदाहरति संशृणुते संशृणुते सम्पश्यते तत्तु दृशेः अग्रे उदाहरिष्यते सम्पश्यते इति आदौ संसर्गपूर्वक श्रुधातोः कथयामः
सन्शृणुते सन्शृण्वाते सन्शृण्वते सन्शृणुषे सन्शृण्वाते सन्शृण्वध्वे सन्शृणु सन्शृण्वे सन्शृण्वावहे सन्शृण्वामहे खलु। ततः अग्रे लिट् लकारः भवति। तत्र सन्शुश्रुवे सन्शुश्रुवाते सन्शुश्रुविरे सन्शुश्रुविथे मध्यमपुरुषे सन्शुश्रुविषे सन्शुश्रुवाथे सन्शुश्रुविध्वे सन्शुश्रुवे सन्शुश्रुविवहे सन्शुश्रुविमहे खलु। लोटि क्षन्तव्य लुटि संश्रोता संश्रोतारौ संश्रोतारः संश्रोतासे संश्रोतासाथे संश्रोताध्वे संश्रोताहे संश्रोतास्वहे संश्रोतास्महे लृटि संश्रोष्यते संश्रोष्येते संश्रोष्यन्ते संश्रोष्यसे संश्रोष्येथे संश्रोष्यध्वे संश्रोष्ये संश्रोष्यावहे संश्रोष्यामहे। ततः लोटि संशृणुतां सन्शृण्वातां सन्शृण्वन्तां सन्शृणुष्व सन्शृण्वाथां सन्शृणुध्वं सन्शृणुवै सन्शृणुवावहै सन्शृणुवामहै। सम्यक्। लङि समशृणुत समशृण्वातां समशृण्वन् समशृणुथाः समशृण्वाथां समशृणुध्वं समशृण्वं समशृण्वे समशृण्वावहि समशृण्वामहि खलु। ततः आशीलिङ्गि नैव लुङ् विधिलिङ्गलकारः लोटः लङः अनन्तरं सन्शृण्वीत सन्शृण्वीयास्तां सन्शृण्वीरन् सन्शृण्वीष्ठाः सन्शृण्वीयास्थां सन्शृण्विड्ढं सन्शृण्वीय सन्शृण्वीवहि सन्शृण्वीमहि लुङि संश्रोषीष्ठ संश्रोषीयास्तां क्षन्तव्य आशीलिङ्गि संश्रोषीष्ठ संश्रोषीयास्तां मया विधिलिङ्गिरूपाणि सम्यक् नोक्तानि, भ्रमवशात् सीयुडागमः तत्र कृतः, अतः पुनः वदामि सन्शृण्वीत सन्शृण्वीयातां सन्शृण्वीरन् सन्शृण्वीथाः सन्शृण्वीयाथां सन्शृण्वीध्वं सन्शृण्वीय सन्शृण्वीवहि सन्शृण्वीमहि। ततः लुङि नैव आशीर्लिङ्गि वदामः अधुना संश्रोषीष्ठ संश्रोषीयास्तां संश्रोषीरन् संश्रोषीष्ठाः संश्रोषीयास्थां संश्रोषीध्वं संश्रोषीय संश्रोषीवहि संश्रोषीमहि। अधुना लुङि वदामः समश्रोष्ट समश्रोषातां समश्रोषता समश्रोष्ठाः समश्रोषाथां समश्रोध्वं समश्रोषे समश्रोषावहि समश्रोषामहि। लृङि समश्रोष्यत समश्रोष्येतां समश्रोष्यन्त समश्रोष्यथाः समश्रोष्येथां समश्रोष्यध्वं समश्रोष्ये समश्रोष्यावहि समश्रोष्यामहि। इमानि रूपाणि भवन्ति। सम्यक्। ततः अग्रे व्याख्याता कथयति दृशेरुदाहरति सम्पश्यते इति। सम्पश्यते इति मूले दृश्यते खलु, अतः दृशिरप्रेक्षणे। ततः प्रकृते दृश इत्यस्य पाघ्राद्मा इत्यनेन पश्यादेशः भवति खलु, अतः एतादृशानि रूपाणि लभ्यन्ते। सम्पश्यते सम्पश्येते सम्पश्यन्ते सम्पश्यसे सम्पश्येथे सम्पश्यध्वे सम्पश्ये सम्पश्यावहि सम्पश्यामहे। आत्मनेपदत्वं तु प्रकृतवार्तिकद्वारा। लिटि अत्र तु पश्यादेशः न, सः तु शितिपरत एव, अर्थात् सार्वधातुलकारविषय एव। लिटि वदामः सन्ददृशे सन्ददृशाते सन्ददृशिरे सन्ददृशे सन्ददृशिषे सन्ददृशाथे सन्ददृशिध्वे सन्ददृशे सन्ददृशिवहे सन्ददृशिमहे। लुटि संद्रष्टा संद्रष्टारौ संद्रष्टारः संद्रष्टासे संद्रष्टासाथे संद्रष्टाध्वे संद्रष्टाहे संद्रष्टास्वहे संद्रष्टास्महे। ततः लृडि
संद्रक्षते संद्रक्ष्यते संद्रक्ष्यन्ते संद्रक्ष्यसे संद्रक्ष्येथे संद्रक्ष्यध्वे संद्रक्षे संद्रक्ष्यावहे संद्रक्ष्यामहे। लोटी संपश्यतां संपश्येतां संपश्यन्तां संपश्यस्व संपश्येथां संपश्यध्वं संपश्यै संपश्यावहै संपश्यामहै। ततश्च लङि समपश्यता समपश्येतां समपश्यन्त समपश्यथाः समपश्येथां समपश्यध्वं समपश्ये समपश्यावहि समपश्यामहि। विधिनि संपश्येता संपश्येयातां संपश्येरन् संपश्येथाः संपश्येयाथां संपश्येध्वं संपश्येय संपश्येवहि संपश्येमहि। आश्रीलिङ्गि संद्रक्षीष्ठ संद्रक्षीयास्तां संद्रक्षीरन् संद्रक्षीष्ठाः संद्रक्षीयास्थां संद्रक्षीध्वं संद्रक्षीय संद्रक्षीवहि संद्रक्षीमहि। खलु। ततः अग्रे लुङ्लकारे वदामः समदृष्टा समदृशातां समदृशत समदृष्टाः समदृशाथां समदृढ्वं समदृशी समदृश्वहि समदृश्महि। लृङि समद्रक्ष्यत समद्रक्ष्येतां समद्रक्ष्यन्त समद्रक्षथाः समद्रक्षेथां समद्रक्षध्वं समद्रक्ष्ये समद्रक्ष्यावहि समद्रक्ष्यामहि। इमानि रूपाणि अत्र भवन्ति। अग्रे उच्यते अकर्मकादित्येव। कथयति समोगमरुचिभ्याम् इत्यत्र अकर्मकादित्यनुवृत्तेः अभ्युपगतत्वेन तत्रोपसङ्ख्यातवार्तिके अस्मिन् तदनुवृत्तेः युक्तत्वादिति भावः। नाम सः अकर्मकत्वसम्बन्धः अत्रापि भवति इति भावः। अतएवेति मूले पश्यन्तु अतएव रक्षांसीति पुरापि संशृणुमहे इति मुरारिप्रयोगः प्रामादिकत्याहुः। एवं खलु। अत्र सकर्मकत्वे सत्यपि तेन आत्मनेपदत्वं विहितं वर्तते तन्न युज्यते। कथयति प्रामादिक इत्याहुः इत्यत्र अन्वयः। कथयति सकर्मकत्वेन आत्मनेपद असम्भवात् इति भावः। अध्याहारो वेति तदेव पूर्ववद अध्याहार आश्रयणं व्याख्याता कथेन अस्ति। अध्याहारो वा इति कथयद्भ्यः इति कथयति इति कथयद्भ्यः इत्यध्याहारो वा इत्यन्वयः। कथं तर्हि भवति वाक्यं कथमवगन्तव्यं मुरारेः तत् कथयति अग्रे। तथा च रक्षांसीति कथयद्भ्यः पुरा संशृणुमहे इत्यत्र कथने एव रक्षसाम् अन्वितत्वात् श्रुवः अकर्मकत्वात् आत्मनेपदं निर्बाधमिति भावः इति उच्यते। एवं खलु। अग्रे कथयति अथास्मिन् अकर्मकाधिकारे अतीव मुख्यः विषयः अधुना अस्माकं पुरतः आगच्छन्नस्ति। अथास्मिन् अकर्मकाधिकारे हनिगम्यादीनाम् एवं खलु कथम् अकर्मकता इति चेत् शृणु। हनिगम्यादिनां कुतः आरब्धम् आङो हमयनः इत्यतः समोगमरुचिभ्याम् इत्यत्र च तेषाम् अकर्मकत्वं कथम् इति यतः हनहिंसा अगत्योः तं हन्ति ग्रामं गच्छति एवं रीत्या उपसर्गबलादपि अकर्मकत्वं कथम् इति चेत् सः विषयः अत्र उच्यमानः अस्ति। यद्यपि अयं विषयः अस्माभिः नाम एषा कारिका भूषणसारग्रन्थस्थः अयं श्लोकः यद्यपि अस्माभिः तत्र पूर्वं कारके वा कारकप्रकरणे एकत्र स्मृतमासीत् अयं विषयः उपस्थितः तत्र मूले एव आसीत् धात्वर्थेनोपसङ्ग्रहात् अथवा धातोरर्थान्तरे वृत्ते इति किमपि तत्र मूले एव आगतमासीत्। तत्र मया संक्षेपेण
एषा कारिका अथवा अयं श्लोकः तत्र मया व्याख्यात आसीत्। अधुना तु तावत् अग्रे एषा कारिका प्रकृतिमूले एव अस्माकं पुरतः उपस्थिता वर्तते। श्लोकं पठामः। धातोरर्थान्तरे वृत्तेः धात्वर्थेनोपसङ्ग्रहात् प्रसिद्धेरविवक्षातः कर्मणो कर्मिका क्रिया। व्याख्याता विच्छिद्य अन्वयमुखेन तत्र श्लोकस्य अर्थं बोधयन् अस्ति। कथयति धातोः अर्थान्तरे वृत्तेः इति धात्वर्थेनोपसङ्ग्रहात् इति धात्वर्थेनोसङ्ग्रहात् इति जातमस्ति। पकारः मम टीकायां तत्र किञ्चित् दोषः जातः अस्ति, अतः तत्र पकाराकार रूपं शब्दरूपं योजयन्तु। धात्वर्थेनोपसङ्ग्रहादिति अग्रे कथयति प्रसिद्धेरिति अविवक्षातः इति चत्वारि वाक्यानि अत्र सम्पद्यन्ते। सम्यक्। चतुर्षु अपि वाक्येषु किं सम्पद्यते तदग्रे कथयति। अकर्मिका क्रिया इति सर्वत्र अन्वेति। अन्ते उक्तं खलु कर्मणः अकर्मिका क्रिया। कथयति कर्मणः इति तु द्वितीयादिषु वाक्येषु अन्वेति। द्वितीयादिषु वाक्येषु द्वितीयादीनि वाक्यानि यानि वर्तन्ते। धात्वर्थेनोपसङ्ग्रहात् प्रसिद्धेर्विवक्षातः कर्मणः अकर्मिका क्रिया भवति। धातोरर्थान्तरे वृत्तेः इत्यत्रापि सम्बध्यते वा इति तु द्रष्टव्यं। कर्मणः इति तु द्वितीयादिषु वाक्येषु अन्वेति। नाम प्रथमे वाक्ये नान्वेति इति किं कर्मणः इति तत् किमर्थं तद् अग्रे कदाचित् स्फुटी भवेत् सः विषयः। सद्यः नाम श्लोकस्य सरलार्थं यदि कथयामः, नाम एतैः चतुर्भिः कारणैः अथवा एतैः चतुर्भिः प्रकारैः तत्र सकर्मिका अपि काचित् क्रिया अस्ति चेत् तस्याः अकर्मकत्वं सम्पद्यते। अथवा कश्चन धातुः सकर्मकः अस्ति चेदपि सः धातुः अकर्मकः सम्पद्यते इति विशेषः अस्ति। एतेन अत्र अकर्मकप्रकरणे तत्समोपमृच्छिभ्याम् अपि च आङ्नियमहनः इत्यतः आरभ्य यद् वयं कर्मकाच्च अकर्मकाच्च इत्यतः अपि तेषाम् अकर्मकत्वं कथं भवति इत्यपि विषयः अस्माकं स्फुटः भविष्यति। सम्यक्। तत्र क्रमशः उदाहरति। धातोः अर्थान्तरे वृत्तेः इत्येतस्य उदाहरणं तत्र ग्रन्थकारेण उच्यमानं वर्तते। भारं वहति भारम् इति। वह धातोः प्रापणार्थः तदेव कथयति व्याख्यातः प्रापयति इत्यर्थः। एवं खलु। तदा कथयति अत्र सकर्मकत्वमिति भावः। कथयति अस्य अर्थान्तरे क्वचित् अकर्मकत्वम् उदाहरति। नदी वहति, मूले पश्यन्तु, नदी वहति स्यन्दते इत्यर्थः। नद्याः स्यन्दनं भवति इति। एवं खलु। तदेव कथयति प्रस्रवति इत्यर्थः। तर्हि पश्यन्तु, अवधेयः अंशः अवधेयः विषयः कः अस्ति अत्र? धातुः समानः। एवं खलु। तत्र यदा प्रापणार्थः वर्तते तदा सकर्मकत्वं, यदा स्यन्दनार्थः वर्तते तदा अकर्मकत्वं। तद्धातोः अर्थशक्त्या सकर्मकत्वम् अकर्मकत्वं च धातुः गृह्णाति। प्रापणार्थे सकर्मकत्वं भवति, वहति स्यन्दते। तत्र कर्मणः योग्यता एव नास्ति, अतः सकर्मकत्वमपि धातोस्तस्य न भवति। एवं खलु। अतः
धातोः अर्थान्तरे वृत्तिः नाम अर्थान्तरवशात् यद्यपि वः प्रापणे धातु सकर्मक एव, परन्तु धातवः अनेकार्थकाः भवन्ति इत्यपि उच्यते खलु। अतः लक्ष्यानुरोधेन प्रयोगानुरोधेन क्वचित् अयं धातुः स्यन्दनार्थे अपि प्रयुज्यते। तत्र प्रयोगः एव प्रमाणं भवति। नदी वहति, नदी वहति नाम नदी नयति क्वचित् इति नास्ति खलु। नाम नद्यां विद्यमानं जलं प्रस्रवति नाम तस्य प्रवाहः जायमानः वर्तते, तत्र स्यन्दनं जायमानं वर्तते इति भावः। एवं खलु इति प्रथमं कारणं यत् धात्वर्थेन उपसङ्ग्रहः नाम क्षन्तव्यं धातोः अर्थान्तरे वृत्तिः नाम धातोः अन्यः कश्चन अर्थः यदि उपस्थितः भवति तर्हि अपि तत्र तस्मात् धातोः परतः विद्यमानस्य तस्मात् धातोः सः धातुः सकर्मकः अस्ति चेदपि सः अकर्मकः सम्पद्यते। द्वितीयः प्रकारः तत्र जीवतीति एवं खलु, नृत्यतीति उदाहरणद्वयं दत्तं। जीवेः प्राणधारणम् अर्थः, जीवप्राणधारणे नृत्येस्तु अङ्गविक्षेपः, नृतिगात्रविक्षेपे इति खलु पठितं। उभयत्रापि कर्मणः धात्वर्थान्तरभावात् कर्मणः धातोः अर्थेव अन्तर्भावः भवति। न सकर्मकत्वम् इति सुभात्मनः क्यचि इति सूत्रे भाष्ये स्पष्टम् इत्युच्यते। नाम धातोः अर्थे एव कर्मणः अत्र अन्तर्भावः भवति। कर्म अत्र धातोः अर्थे एव समाहितं भवति, अन्तर्निहितं भवति। जीवप्राणधारणे नाम प्राणानां धारणं, प्राणाः तत्र कर्मभूताः भवन्ति, परन्तु धातोः अर्थेव तस्य अन्तर्भावः क्रियते। अतः धात्वर्थेनोपसङ्ग्रहाः नाम धात्वर्थेन एव कर्मणः यत्र उपसङ्ग्रहः, धात्वर्थे एव तस्य कर्मणः विलयः अथवा कर्मणः धात्वर्थे एव यत्र धात्वर्थेन एव धातोः अर्थे एव यदा धात्वर्थे एव यदा कर्मणः विलयः अथवा सम्मेलनं कृतं भवति तदापि तत्र अकर्मकता भवति धातोः। अतः जीवधातुः, नृतिधातुः, नृत्यार्थे अयञ्च धातुः, एतद्धातुः, एतादृशाः धातवः अकर्मकाः भवन्ति। तदेव कथयन्नस्ति, तदेव उक्तमेव, भाष्ये स्पष्टम् अस्तु। एवं तृतीयं भवति, तत्र उक्तं खलु तृतीयं वाक्यं प्रसिद्धेः, तदर्थं मूले कथयति प्रसिद्धेः मेघो वर्षति, व्याख्याते मेघो वर्षति इति कथयति। वर्षणकर्मणः जलस्य प्रसिद्धत्वात् अकर्मकत्वम्। खलु मेघः वर्षति, कस्य वर्षणं जायते? जलस्य वर्षणं खलु जायते इति प्रसिद्धिः वर्तते सर्वत्र। तत्र मेघः वर्षति इत्युक्ते सत्येव एषा स्पष्टता भवति, आं जलस्य वर्षणं भविष्यति। अतः तत्र प्रसिद्धिः एषा, प्रसिद्धिः कारणात् तत्र सकर्मकः सन्नपि अयं धातुः अकर्मकः सम्पद्यते वृष इति वर्षणार्थकः यः धातुः वर्तते। एवं खलु, अतः एतादृशस्थलेपि प्रसिद्धेः अकर्मकत्वं जायते, प्रसिद्धत्वात् धातोः अकर्मकत्वं जायते। ततः कर्मणः अविवक्षातः यथा हितान्न यः सन् शृणुते स किं प्रभुः, व्याख्याता कथयति एतद् भारवीप्रयोगः वर्तते, किरातार्जुनीयप्रयोगः।
कथयति हितात् अस्तु अत्र विचारः अस्ति एतं विचारम् अग्रिमे पाठे पठिष्यामः अद्यतनपाठः तावत् अत्रैव उपसंह्रियते मङ्गलं कुर्मः कर्मणः अविवक्षातः यथा इति मूले अपि इत्यतः आरभ्य अग्रे पठिष्यामः मङ्गलं श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः एवञ्च तत्र तिङन्ते नामधातुप्रकरणस्यास्य अस्माकं क्रमे एष अष्टमः पाठः सम्पन्नतां गतः नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।